ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పతః శృణ్వన్నోతిభిశ్చేదసాదనం ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజినీపతి ధీనామభిత్రయవతు. గణేశాయ నమః. సరస్వత్యై నమః. శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం భద్రం కర్ణేభిః శృణుయామ దేవాః భద్రం పశ్యేమాక్షభిర్యజత్రాః స్థిరైరంగైః స్తుష్టువాగుంసస్తనుర్భిః వ్యశేమ దేవహితం యదాయుః. స్వస్తి న ఇంద్రో వృద్ధశ్రవాः స్వస్తి నః పూషా విశ్వవేదాः స్వస్తి నస్తార్క్ష్యో అరిష్టనేమిః స్వస్తి నో బృహస్పతిర్దధాతు. ఓం శాంతి శాంతి శాంతి. నమస్తే గణపతయే త్వమేవ ప్రత్యక్షం తత్వమసి త్వమేవ కేవలం కర్తాసి త్వమేవ కేవలం ధర్తాసి త్వమేవ కేవలం హర్తాసి త్వమేవ సర్వం కల్విదం బ్రహ్మాసి త్వం సాక్షాదాత్మాసి నిత్యం. ఋతం వచ్మి సత్యం వచ్మి అవత్వం మాం అవవక్తారం అవశ్రోతారం అవధాతారం అవధాతారం అవానుచారమవశిష్యం అవపశ్చాదాహాత్ అవపురస్తాహాత్ అవోత్తరాతాహాత్ అవదక్షిణాతాహాత్ అవచోర్ధ్వాతాహాత్ అవాధరాతాహాత్. సర్వతో మాం పాహి పాహి సమంతాత్. త్వం వాङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति. त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वा आत्पदानि त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्तु वरोम्. गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारपरधरः अद्धेहेन्दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपम्. गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च आन्त्यरूपम् बिन्दुरुत्तररूपम् नाथसन्धानम् संहिता सन्धिः ऐषा गणेशविद्या गणकर्षिः निश्रुतगायत्री छन्दः गणपतिर्देवता. ओं गणपतये नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं वरं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां परः. नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः. ओं निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः स्वर्णाय नमः स्वर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः जलाय नमः
ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रम् पवित्रम् सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व माम् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिके प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुख प्रचोदयात् तत्पुरुषाय विद्महे स्वर्णपक्षाय धीमहि तन्नो गरुड प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् वज्रगणाय विद्महे तीक्ष्णकृष्णाय धीमहि तन्नो नारायणः प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्य प्रचोदयात् वैश्वानराय विद्महे लीलाय धीमहि तन्नो अग्नि प्रचोदयात् महादेवी विद्महे विष्णुपत्नीस्य धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् महाईश्वराय विद्महे सत्यदेवाय धीमहि अन्नः सर्व प्रचोदयात् सायरामाय विद्महे आत्मारामाय धीमहि तन्नो भावा प्रचोदयात् आञ्जनेयाय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात् सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वम् नारायणम् देवमक्षरम् परमम् पदम् विश्वतः परमान्नित्यम् विश्वम् नारायणम् हरिम् विश्वमेवेदम् पुरुषत्वद्विश्वपदीपदे अदम् विश्वस्यात्मेश्वरम् शाश्वतम् शिवमच्युतम् नारायणम् महाग्नेयम् विश्वात्मानम् परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरम् ब्रह्म नारायणः परः नारायणपरो जाताध्यानम् नारायणः परः यश्च किञ्चित् जगत्सर्वम् दृश्यते सूयदेव अन्तर्बहिस्तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविम् समुद्रयन्तम् भीष्मशम्भुवम् पद्मकोशप्रदेशाकम् मृगयम् चाप्यवामहम् अनिष्टाविदस्यान्तेनाभ्यामुपरितिष्ठते द्वारमालाकुलम् भाति विश्वस्यायतनम् महत् सन्ततकम् सलाकस्वरम् प्रत्यागोषन्निमम् अस्यान्ते सुशलकम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विष्णार्तिर्विष्णुतोमुखः सोऽग्रभगवजम् तिष्ठन्नाहारपदकविः श्रीगोर्धमदशाहीरश्मयस्तसन्ततः सन्धावयति स्वम् देहमापादतलमस्तकः तस्य मध्ये मण्डिकाणियोऽर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे भवास्मरः दैवार्षुकवत्तन्येनाभास्वत्रोमः तस्या आश्राया मध्ये परमा आत्मा व्यवस्थितः तब्रह्म स शिवः स हरिसेन्द्र सोऽक्षरः परमेश्वराट् सत्यम् परम् ब्रह्म पुरुषम् कृष्णपिङ्गलम् ओर्धयतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्
जातवेदसे सुनपामसो ममरादीयतो निदहादिवेदः तनः परिषदु दुर्गाणि विश्वानावे वसन्तुन्द्रजात्यग्निः तामग्निवर्णां दुर्गाज्वलन्तीं वयोधनीं कर्मफले दुष्टाम् दुर्गाम् देवीं शरणमहं प्रपद्ये सुतरसरसे नमः अग्ने त्वं वारयार्भ्यो अस्मान् स्वस्ति दुर्गाणि विश्वा ओश्च मृद्वे बहुलानुर्वे भवातो गायतनयायशिन्योः विश्वाणिनो दुर्गः जातवेदस्सुन्नावादृशादिवर्षे अग्ने त्रिमन्मनसा गृणानोऽस्माकं बोध्यजातूनाम् प्रतराजितं सहमानमुग्रमग्निहुम्भे परमात्रस्तात् हरः परिषद दुर्गाणि विश्वायामद्देवो अधिरुदितात्यग्निः रत्नादिकमेभ्योद्वरेण धनाथो दानभ्यदसि स्वाञ्चा आज्ञेर्धनो विप्रय स्वास्मभ्यं दशोपगमाय जस्व ओभिर्जुष्टमहिजोनिषिग्धन्तवेहेन्द्रविष्णोरणसुन्दरेम आगमसविष्णोऽपि सम्पदानो वैष्णवीं लोकहिमालयन्ताम् आत्यायनाय विद्महे कन्यकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् मेधा देवी जुषमाणा न आघात् विश्वादि भद्रा सुमनस्यमाना रयादिष्टानुदमाना दुरुक्तान् बृहत्वदेम विदते सुवीराः त्वया जुष्टरुदर्भवति देवि त्वया ब्रह्मा गतश्रेरुदत्वया त्वया जुष्टश्चित्रम् विन्दते पशुतानो जुषद्भद्रविणो न मेदे एदाम् महीन्द्रो ददातु मेदान् देवे सरस्वते एदाम् मे अश्विना भुवावादत्ताम् पुष्करस्रजा अप्सरासु जया मेधा गन्धर्वेषु जन्मनः देवीं मेधा सरस्वते सामाम् मेधा सुरभिर्जुषतागुस्वाहा आमाम् मेधा सुरभिर्विश्वरूपा हिरण्यवर्णाजगदेजगम्याम् ओर्जस्वते वयसा बिन्वमाना सामाम् मेधा सुप्रतीकाजुषन्ताम् मयि मेधाम् मयि प्रजाम् मयि अग्निस्तेजो ददातु मयि मेधाम् मयि प्रजाम् मयेन्द्रेन्द्रियम् ददातु मयि मेधाम् मयि प्रजाम् मयि सूर्यो व्राजो ददातु हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् न कर्मणा न प्रजया धनेरत्यागेनैके अमृतत्वमानशुः परेण नागम् निहितम् गुहायाम् विभ्राजते तत्यतयो विशन्ति वेदान्तविज्ञाननिश्चितार्थासन्न्यासयोगाध्यतयः शुद्धतत्त्वाः ते ब्रह्मलोके दुपरान्तकाले वरामृतात् परिमुच्यन्ति सर्वे अखरम् विभावम् परमेश्वभूतम् यत्पुण्डरीकम् पुरमध्यतग्रस्तम् तत्रापि दग्रम् गगनम् विशोघस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वर प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य परः महेश्वरः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यबहुतो दैशभे नमः नमस्ते अस्तु तन्मने बाहुभ्यामुदधे नमः या देषु शिवतमा शिवम् बभूवते तनु शिवाशरव्यायातमदयानो रुद्रमृणये या ते रुद्रशिवातनूरघोरापापकारिणी तयानस्तनुभाजन्तमया गिरिशन्ताभिचाकशी या विशुम् गिरिशन्तहस्तेऽपि वर्षस्तवे शिवाङ्गिरिध्रताम् गुरुमाहि गुंसे पुरुषम् जगत् शिवेण वचसाद्वा गिरिशाच्छावदामसि यथा सर्वमिज्जगत् यक्ष्मघुम् सुमना असत् अद्य वोचति भक्ता प्रथमो देव्योऽभिषगे अयीकृत्य सर्वान् सर्वाच्च यातु धान्यः असौ व्यस्ताम् प्रवारुणसमभृत्सु मङ्गलः ये चेमागुम् रुद्राभितो दिक्षु श्रुता सखत्रतो वैशाखम् वेणयीमे असौ यो सर्पतिनीलग्रीवो विलोहितः उदयनम् गोपादृशन्नदृशन्नधार्यः उदयनम् विश्वाभूतानि सृष्टो मृळयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वारोऽहम् तेभ्यो कर्णमः प्रपञ्चतन्मनस्तुभयोराग्नियोर्जाम् यास्तदेहस्तेजवः परातापगमो मम अवदत्य सनुस्वगुम् सहस्राक्षसुते गाजिमोनस्वमना भव विद्यन्तनुर्गवर्धिनो विशल्यो बाणभागुम् हुत अनेसन्नस्य महापुरुषशङ्करिः यासे धर्मे दुष्टमहस्ते बभूव देदनु तयास्मान् विश्वधस्त्वमक्ष्मया परिभुजा नमस्ते अस्मायुधायान तथाय दृष्टवे उभाभ्यामुदधे नमो बाहुभ्याम् तव तन्मने हरिधे तन्मनो हेतिरस्मान् वृणक्तु विश्वतः अथो ये
प्रतिष्ठवारे अस्मन्निदेहितम् शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। हर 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 नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे पदाय च दूरे पदाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च गोल्याय च नमः आर्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः अधार्याय लाभ्याय च नमः षष्ट्याय च वेद्याय च नमः गत्याय च प्रवाक्याय च त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकवन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकवन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकवन्दनान् मृत्योर्मुक्षीयमामृतात् च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे त्रयश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे श्रेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे प्रदोश्च मे श्रीरं च मे लयश्च मरुतं च मे अमृतं च मे यक्ष्मं च मे नामयश्च मे जीवादुश्च मे दीर्घायुध्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सौषा च मे सुदिनं च मे ॐ चोपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद आयतनवान् भवति आपो वाग्नेरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तमन्नपामायतनम् आयतनवान् भवति योमशतपदायतनं वेद आयतनवान् भवति आपो वा अमुष्यतपदायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वापामायतनम् आयतनवान् भवति यश्चन्द्रमदायतनं वेद आयतनवान् भवति आपो वै चन्द्रमदायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वापामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति
यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सुराभं प्रतिष्ठितां वेद तत्येव तिष्ठति राजाधिराजाय प्रदय्यसाहिने नमो वयं वै श्रवणाय कुर्महे तमे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम वराणों नमः यदि परमालीगदीशारङ्गे शङ्गे चक्रे सनन्दये प्रेमान्नारायणो विष्णुर्वासुदेवो विरक्षतो परमालीगदीशारङ्गे शङ्गे चक्रे सनन्दये प्रेमान्नारायणो विष्णुर्वासुदेवो विरक्षतो परमालीगदीशारङ्गे शङ्गे चक्रे सनन्दये प्रेमान्नारायणो विष्णुर्वासुदेवो विरक्षतो श्रीवासुदेवो विरक्षतो नमः इति यदक्षरपदभ्रष्टं मात्राहीनं भवेत् तत्सर्वं वन्दे नारायणमूर्ते यदर्शनन्तमात्राणि स्वधाराणि च योनानि जातिरेखानि ईश्वरः अपराधधात्राणि हृदयहर्निशम्मयः दासोऽयमिति मामत्वा समस्तदा ईश्वरः अन्यथा शरणं नास्ति भवेव शरणं मम तस्मात् कारुण्यभावेन रक्षरक्षदा ईश्वरः हरिः ओम् दत्तत्रयीश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरिः गजमुख गणपति देवा गणेश गजमुख गणपति देवा गणेश गजमुख गणपति देवा गणेश गजमुख गणपति देवा गणेश शरणं देवा गणेश शरणं देवा गणेश गजमुख गणपति देवा गणेश गजमुख गणपति देवा पार्वती नंदन हे परमेश जय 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 देवा गणेश जय जय देवा गणेश जय जय देवा गणेश जय जय देवा गणेश गणपति देवा गणेश शरणं देवा गणेश गजमुख गणपति देवा गणेश पार्वती नंदन हे परमेश जय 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 देवा गणेश
रघुनाथनंदन रघुपते राघव राजा राम रघुपते राघव राजा राम रघुपते राघव राजा राम रघुपते राघव राजा राम ओ राजा राम ओ राजा राम ओ राजा राम ओ राजा राम रघुपते राघव राजा राम रघुपते राघव राजा शरते राम जय जय राम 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 कुलभूषण राजा राम कुलभूषण राजा राम
रघुनंदन दशरथ नंदन रघुनंदन दशरथ नंदन रघुनंदन दशरथ नंदन रघुनंदन दशरथ नंदन राधीश्वर राम राधीश्वर राम राधीश्वर राम राधीश्वर राम प्रिय वैकुंठ धाम प्रिय वैकुंठ राम प्रिय वैकुंठ राम रामी राम
दशरथ नंदन हरि जय राम देहि प्रिय वैकुंठ धाम रामे रामेति राम रामे रामेति राम रामे रामेति राम श्री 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 राम Shri Ram, Shri Ram. Raghunandana, Sharathanandana. Shri Ram, Janaki, बैठे हैं मेरे सीने में. Shri Ram, Janaki, बैठे हैं मेरे सीने में. देख लो मेरे दिल के नगीने में, देख लो मेरे दिल के नगीने में. Shri Ram, Janaki, बैठे हैं मेरे सीने में. Shri Ram, Janaki, बैठे हैं मेरे सीने में. Shri Ram, रतिया हूँ मैं राम सुमिरन करूँ, राम सुमिरन करूँ. प्रिया राम का सदा ही मैं चिंतन करूँ, राम का सदा ही मैं चिंतन करूँ. रतिया हूँ मैं राम सुमिरन करूँ, रतिया हूँ मैं राम सुमिरन करूँ. प्रिया राम का सदा ही मैं चिंतन करूँ, राम का सदा ही मैं चिंतन करूँ. सच्चा आनंद है जीने में, सच्चा आनंद है जीने में. श्री राम जानकी बैठे हैं मेरे सीने में. श्री राम जानकी बैठे हैं मेरे सीने में. श्री राम और जीना है सबको ये दिखला दिया, जीना है सबको ये दिखला दिया. जीने मस्ती है सबको बतला दिया, जीने मस्ती है सबको बतला दिया. जीना है सबको ये बतला दिया, भक्ति में मस्ती है सबको बतला दिया. कोई आनंद है जीने में, सच्चा आनंद है जीने में. श्री राम जानकी बैठे हैं मेरे सीने में. राम जानकी बैठे हैं मेरे सीने में. देख लो मेरे दिल के नगीने में, देख लो मेरे दिल के नगीने में. श्री राम जानकी बैठे हैं मेरे सीने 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 में. शांति शांति शांति. समस्त लोका सुखिनो भवन्तु, समस्त लोका सुखिनो भवन्तु, समस्त लोका सुखिनो भवन्तु. शांति शांति शांति. जय बोलो भगवान श्री सत्य साई बाबा जी की जय.